अत्याशा आत्मनाशाय। मरालदेशस्य राजनर्तकी कदाचित् सन्धिपीडाकारणतः दशाधिकदिनानि आस्थानं प्रति न आगतवती। राजा आदिनं राज्यभारनिर्वहणात् यां श्रान्तिं प्राप्नोति स्म तां राजनर्तक्याः नृत्यस्य दर्शनतः अपनयति स्म। ततः उल्लासं च प्राप्नोति स्म। नित्यकार्यक्रमे जायमानः अल्पः व्यत्ययः अपि तस्य असन्तोषाय भवति स्म। नृत्यस्य अदर्शनात् राजव्यवहारे अपि राज्ञः आसक्तिः दिने दिने न्यूना जाता। एतद्दृष्ट्वा मन्त्री चिन्ताक्रान्तः अभवत्। राजा नर्तक्याः नृत्यस्य दासः जातः खलु इति चिन्तयन् सः यथाम् अपि अनुभूतवान्। राजनर्तक्याः स्वास्थ्यं कथम् अस्ति इति मया स्वयं द्रष्टव्यम् इति चिन्तयन् मन्त्री कदाचित् तस्याः गृहं गतवान्। यदा सः गृहं प्राप्तवान् तदा अन्तः प्रचलत् सम्भाषणं तस्य कर्णयोः पतितम्। आश्चर्येण सः तत्रैव स्थितवान्। राजनर्तकी मातरं वदन्ती आसीत्, अम्ब 10 दिनानि यावत् नृत्यं नादृष्टम् इत्यतः राजा हतप्रभः जातः अस्ति इति श्रूयते। मम उपस्थितेः अपरिहार्यता तेन अनुभूता अस्ति। यद्यपि इदानीम् अहं स्वस्था अस्मि, तथापि इतोपि सप्ताहं यावत् अहं राजास्थानं नागमिष्यामि। तावता नितरां निर्विण्णः भविष्यति राजा। तदा मया यत् प्रार्थयिष्यते तत् अवश्यं दास्यते तेन। एतां स्थितिम् अवलम्ब्य मया संस्थानस्य कस्यचित् आधिपत्यं प्राप्स्यते इति। एतत् श्रुत्वा नर्तक्याः माता न ज्ञायते कीदृशः कालः उपस्थितः इति। यदा मम तारुण्यम् आसीत् तदा मया अपि नृत्यं क्रियते स्म। महाराजः यत् ददाति तत् सन्तोषेण स्वीक्रियते स्म। अन्याः नर्तक्यः अपि एवमेव कुर्वन्ति स्म। किन्तु इदानीं कालः परिवृत्तः अस्ति। भवादृशीनाम् अभिमानः न कलासु अपि तु धने। अहो विसङ्गतिः इति वदन्ती दीर्घं निःश्वसितवती। एतस्य श्रवणात् मन्त्री वस्तुस्थितिं ज्ञातवान्। सः ततः एव प्रतिनिवृत्य राज्ञः विश्रान्तिगृहं प्रविश्य, महाराज, आस्थानवैद्यः वदति यत् राजनर्तकी इतोपि सप्ताहत्रयं यावत् आस्थाने नृत्यं कर्तुं न शक्नुयात् इति। अतः भवतः मनोल्लासार्थम् अहम् अन्यां व्यवस्थां चिन्तितवान् अस्मि इति वदन् कोणस्थं चतुरङ्गफलकम् आनीय राज्ञः पुरतः प्रसारितवान्। तद्दृष्ट्वा राजा, एतां क्रीडाम् अहं न जानामि एव खलु इति निरुत्साहेन उक्तवान्। क्रीडनक्रमम् अहं बोधयिष्यामि। महाराजादीनां निमित्तम् एव योग्या अस्ति एषा क्रीडा। बुद्धिशक्तेः प्रवर्धिका एषा न कठिना इति वदन् मन्त्री उत्साहवर्धकशैल्या चतुरङ्गक्रीडाक्रमं बोधितवान्। दिनचतुष्टयाभ्यन्तरे तस्यां क्रीडायां राज्ञः आसक्तिः प्रवृद्धा। ततः सप्ताहाभ्यन्तरे राज्ञः आसक्तिः नितरां प्रवृद्धा। अतः सः मन्त्रिणम् उद्दिश्य, मन्त्रिवर्य, किञ्चित् कालं चतुरङ्गक्रीडया मनः विनोदयाम तावत् इति निमन्त्रणम् आरब्धवान्। एवम् एवामासः अतीतः। ततः कदाचित् राजा मन्त्रिणम् उद्दिश्य, राज्यकार्यस्य भारात् श्रान्तायाः बुद्धेः शक्तिम् उत्साहं च वर्धयितुं समर्थायाम् एतस्यां क्रीडायां सत्यां किं नर्तक्याः उपस्थित्या नृत्यस्य दर्शनात् तु विनोदः प्राप्यते, न तु बुद्धिशक्तिः वर्धते। एतया क्रीडया तु उभयम् अपि साध्यते। अतः नर्तकीं यथोचितं सत्कृत्य इतः प्रेषयतु तावत् इति उक्तवान्। मन्त्री तथैव कृतवान्। एतज्ज्ञात्वा राजनर्तक्याः माता पुत्रीम् उद्दिश्य, पश्यतु,
एतत् सर्वं भवत्याः धनदाहस्य फलम्। अत्याशा आत्मनाशाय। इतः परं जीविकार्थं महान् प्रयत्नः करणीयः। योग्यं दण्डनं प्राप्तं भवत्या इति खेदेन उक्तवती।